श्रीचन्द्रमास्तोत्रम्। श्वेताम्बरः श्वेतवपुः किरीटी श्वेतद्युतिर्दण्डधरो द्विबाहुः चन्द्रोऽमृतात्मा वरदः शशाङ्कः श्रेयांसि मह्यं प्रददातु देवः। दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं। क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः हरस्य मुकुटावासः बालचन्द्र नमोऽस्तु ते। सुधायया यत्किरणाः पोषयन्त्योषधीवनं सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनं। राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः। श्वेताम्बरः श्वेतवपुः किरीटी श्वेतद्युतिर्दण्डधरो द्विबाहुः चन्द्रोऽमृतात्मा वरदः शशाङ्कः श्रेयांसि मह्यं प्रददातु देवः। दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं। क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः हरस्य मुकुटावासः बालचन्द्र नमोऽस्तु ते। सुधायया यत्किरणाः पोषयन्त्योषधीवनं सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनं। राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः। श्वेताम्बरः श्वेतवपुः किरीटी श्वेतद्युतिर्दण्डधरो द्विबाहुः चन्द्रोऽमृतात्मा वरदः शशाङ्कः श्रेयांसि मह्यं प्रददातु देवः। दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं। क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः हरस्य मुकुटावासः बालचन्द्र नमोऽस्तु ते। सुधायया यत्किरणाः पोषयन्त्योषधीवनं सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनं। राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः। श्वेताम्बरः श्वेतवपुः किरीटी श्वेतद्युतिर्दण्डधरो द्विबाहुः चन्द्रोऽमृतात्मा वरदः शशाङ्कः श्रेयांसि मह्यं प्रददातु देवः। दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं। क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः हरस्य मुकुटावासः बालचन्द्र नमोऽस्तु ते। सुधायया यत्किरणाः पोषयन्त्योषधीवनं सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनं। राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः। श्वेताम्बरः श्वेतवपुः किरीटी श्वेतद्युतिर्दण्डधरो द्विबाहुः चन्द्रोऽमृतात्मा वरदः शशाङ्कः श्रेयांसि मह्यं प्रददातु देवः। दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः हरस्य मुकुटावासः बालचन्द्र नमोऽस्तु ते। सुधायया यत्किरणाः पोषयन्त्योषधीवनं सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनं। राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः। श्वेताम्बरः श्वेतवपुः किरीटी श्वेतद्युतिर्दण्डधरो द्विबाहुः चन्द्रोऽमृतात्मा वरदः शशाङ्कः श्रेयांसि मह्यं प्रददातु देवः। दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः हरस्य मुकुटावासः बालचन्द्र नमोऽस्तु ते। सुधायया यत्किरणाः पोषयन्त्योषधीवनं सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनं। राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः। श्वेताम्बरः श्वेतवपुः किरीटी श्वेतद्युतिर्दण्डधरो द्विबाहुः चन्द्रोऽमृतात्मा वरदः शशाङ्कः श्रेयांसि मह्यं प्रददातु देवः। दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः हरस्य मुकुटावासः बालचन्द्र नमोऽस्तु ते। सुधायया यत्किरणाः पोषयन्त्योषधीवनं सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनं। राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः। श्वेताम्बरः श्वेतवपुः किरीटी श्वेतद्युतिर्दण्डधरो द्विबाहुः चन्द्रोऽमृतात्मा वरदः शशाङ्कः श्रेयांसि मह्यं प्रददातु देवः। दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः हरस्य मुकुटावासः बालचन्द्र नमोऽस्तु ते। सुधायया यत्किरणाः पोषयन्त्योषधीवनं सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनं। राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः। श्वेताम्बरः श्वेतवपुः किरीटी। श्वेतद्युतिर्दण्डधरो द्विबाहुः चन्द्रोऽमृतात्मा वरदः शशाङ्कः श्रेयांसि मह्यं प्रददातु देवः। दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः हरस्य मुकुटावासः बालचन्द्र नमोऽस्तु ते। सुधायया यत्किरणाः पोषयन्त्योषधीवनं सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनं। राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः। श्वेताम्बरः श्वेतवपुः किरीटी श्वेतद्युतिर्दण्डधरो द्विबाहुः चन्द्रोऽमृतात्मा वरदः शशाङ्कः श्रेयांसि मह्यं प्रददातु देवः। दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः हरस्य मुकुटावासः बालचन्द्र नमोऽस्तु ते। सुधायया यत्किरणाः पोषयन्त्योषधीवनं सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनं। राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः। श्वेताम्बरः श्वेतवपुः किरीटी श्वेतद्युतिर्दण्डधरो द्विबाहुः चन्द्रोऽमृतात्मा वरदः शशाङ्कः श्रेयांसि मह्यं प्रददातु देवः। दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः हरस्य मुकुटावासः बालचन्द्र नमोऽस्तु ते। सुधायया यत्किरणाः पोषयन्त्योषधीवनं सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनं। राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः। श्वेताम्बरः श्वेतवपुः किरीटी श्वेतद्युतिर्दण्डधरो द्विबाहुः चन्द्रोऽमृतात्मा वरदः शशाङ्कः श्रेयांसि मह्यं प्रददातु देवः। दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः हरस्य मुकुटावासः बालचन्द्र नमोऽस्तु ते। सुधायया यत्किरणाः पोषयन्त्योषधीवनं सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनं। राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः। श्वेताम्बरः श्वेतवपुः किरीटी श्वेतद्युतिर्दण्डधरो द्विबाहुः। चन्द्रोऽमृतात्मा वरदः शशाङ्कः। श्रेयांसि मह्यं प्रददातु देवः। दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणम्। क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः। हरस्य मुकुटावासः बालचन्द्र नमोऽस्तु ते। सुधायया यत्किरणाः पोषयन्त्योषधीवनं सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनं। राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः। श्वेताम्बरः श्वेतवपुः किरीटी श्वेतद्युतिर्दण्डधरो द्विबाहुः। चन्द्रोऽमृतात्मा वरदः शशाङ्कः। श्रेयांसि मह्यं प्रददातु देवः। दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणम्। क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः। हरस्य मुकुटावासः बालचन्द्र नमोऽस्तु ते। सुधायया यत्किरणाः पोषयन्त्योषधीवनं सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनं। राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः। श्वेताम्बरः श्वेतवपुः किरीटी श्वेतद्युतिर्दण्डधरो द्विबाहुः। चन्द्रोऽमृतात्मा वरदः शशाङ्कः। श्रेयांसि मह्यं प्रददातु देवः। दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणम्। क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः। हरस्य मुकुटावासः बालचन्द्र नमोऽस्तु ते। सुधायया यत्किरणाः पोषयन्त्योषधीवनं सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनं। राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः। श्वेताम्बरः श्वेतवपुः किरीटी श्वेतद्युतिर्दण्डधरो द्विबाहुः। चन्द्रोऽमृतात्मा वरदः शशाङ्कः। श्रेयांसि मह्यं प्रददातु देवः। दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणम्। क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः। हरस्य मुकुटावासः बालचन्द्र नमोऽस्तु ते। सुधायया यत्किरणाः पोषयन्त्योषधीवनं सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनं। राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः। श्वेताम्बरः श्वेतवपुः किरीटी श्वेतद्युतिर्दण्डधरो द्विबाहुः। चन्द्रोऽमृतात्मा वरदः शशाङ्कः। श्रेयांसि मह्यं प्रददातु देवः। दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं। क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः हरस्य मुकुटावासः बालचन्द्र नमोऽस्तु ते। सुधायया यत्किरणाः पोषयन्त्योषधीवनं सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनं। राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः। श्वेताम्बरः श्वेतवपुः किरीटी श्वेतद्युतिर्दण्डधरो द्विबाहुः चन्द्रोऽमृतात्मा वरदः शशाङ्कः श्रेयांसि मह्यं प्रददातु देवः। दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं। क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः हरस्य मुकुटावासः बालचन्द्र नमोऽस्तु ते। सुधायया यत्किरणाः पोषयन्त्योषधीवनं सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनं। राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः। श्वेताम्बरः श्वेतवपुः किरीटी श्वेतद्युतिर्दण्डधरो द्विबाहुः चन्द्रोऽमृतात्मा वरदः शशाङ्कः श्रेयांसि मह्यं प्रददातु देवः। दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं। क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः हरस्य मुकुटावासः बालचन्द्र नमोऽस्तु ते। सुधायया यत्किरणाः पोषयन्त्योषधीवनं सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनं। राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः। श्वेताम्बरः श्वेतवपुः किरीटी श्वेतद्युतिर्दण्डधरो द्विबाहुः चन्द्रोऽमृतात्मा वरदः शशाङ्कः श्रेयांसि मह्यं प्रददातु देवः। दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं। क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः हरस्य मुकुटावासः बालचन्द्र नमोऽस्तु ते। सुधायया यत्किरणाः पोषयन्त्योषधीवनं सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनं। राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः। श्वेताम्बरः श्वेतवपुः किरीटी श्वेतद्युतिर्दण्डधरो द्विबाहुः चन्द्रोऽमृतात्मा वरदः शशाङ्कः श्रेयांसि मह्यं प्रददातु देवः। दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवम्। नमामि शशिनं सोमं शम्भोर्मुकुटभूषणम्। क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः। हरस्य मुकुटावासः बालचन्द्र नमोऽस्तु ते। सुधायया यत्किरणाः पोषयन्त्योषधीवनम्। सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनम्। राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः। श्वेताम्बरः श्वेतवपुः किरीटी श्वेतद्युतिर्दण्डधरो द्विबाहुः। चन्द्रोऽमृतात्मा वरदः शशाङ्कः श्रेयांसि मह्यं प्रददातु देवः। दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवम्। नमामि शशिनं सोमं शम्भोर्मुकुटभूषणम्। क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः। हरस्य मुकुटावासः बालचन्द्र नमोऽस्तु ते। सुधायया यत्किरणाः पोषयन्त्योषधीवनम्। सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनम्। राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः। श्वेताम्बरः श्वेतवपुः किरीटी श्वेतद्युतिर्दण्डधरो द्विबाहुः। चन्द्रोऽमृतात्मा वरदः शशाङ्कः श्रेयांसि मह्यं प्रददातु देवः। दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवम्। नमामि शशिनं सोमं शम्भोर्मुकुटभूषणम्। क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः। हरस्य मुकुटावासः बालचन्द्र नमोऽस्तु ते। सुधायया यत्किरणाः पोषयन्त्योषधीवनम्। सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनम्। राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः। श्वेताम्बरः श्वेतवपुः किरीटी श्वेतद्युतिर्दण्डधरो द्विबाहुः। चन्द्रोऽमृतात्मा वरदः शशाङ्कः श्रेयांसि मह्यं प्रददातु देवः। दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवम्। नमामि शशिनं सोमं शम्भोर्मुकुटभूषणम्। क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः। हरस्य मुकुटावासः बालचन्द्र नमोऽस्तु ते। सुधायया यत्किरणाः पोषयन्त्योषधीवनम्। सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनम्। राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः। श्वेताम्बरः श्वेतवपुः किरीटी श्वेतद्युतिर्दण्डधरो द्विबाहुः। चन्द्रोऽमृतात्मा वरदः शशाङ्कः श्रेयांसि मह्यं प्रददातु देवः। दधिशङ्खतुषाराभं। क्षीरोदार्णवसम्भवम्। नमामि शशिनं सोमं शम्भोर्मुकुटभूषणम्। क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः। हरस्य मुकुटावासः बालचन्द्र नमोऽस्तु ते। सुधायया यत्किरणाः पोषयन्त्योषधीवनं। सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनं। राकेशं तारकेशं च रोहिणीप्रियसुन्दरं। ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः। श्वेताम्बरः श्वेतवपुः किरीटी श्वेतद्युतिर्दण्डधरो द्विबाहुः। चन्द्रोऽमृतात्मा वरदः शशाङ्कः श्रेयांसि मह्यं प्रददातु देवः। दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवम्। नमामि शशिनं सोमं शम्भोर्मुकुटभूषणम्। क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः। हरस्य मुकुटावासः बालचन्द्र नमोऽस्तु ते। सुधायया यत्किरणाः पोषयन्त्योषधीवनं। सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनं। राकेशं तारकेशं च रोहिणीप्रियसुन्दरं। ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः। श्वेताम्बरः श्वेतवपुः किरीटी श्वेतद्युतिर्दण्डधरो द्विबाहुः। चन्द्रोऽमृतात्मा वरदः शशाङ्कः श्रेयांसि मह्यं प्रददातु देवः। दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवम्। नमामि शशिनं सोमं शम्भोर्मुकुटभूषणम्। क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः। हरस्य मुकुटावासः बालचन्द्र नमोऽस्तु ते। सुधायया यत्किरणाः पोषयन्त्योषधीवनं। सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनं। राकेशं तारकेशं च रोहिणीप्रियसुन्दरं। ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः। श्वेताम्बरः श्वेतवपुः किरीटी श्वेतद्युतिर्दण्डधरो द्विबाहुः। चन्द्रोऽमृतात्मा वरदः शशाङ्कः श्रेयांसि मह्यं प्रददातु देवः। दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवम्। नमामि शशिनं सोमं शम्भोर्मुकुटभूषणम्। क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः। हरस्य मुकुटावासः बालचन्द्र नमोऽस्तु ते। सुधायया यत्किरणाः पोषयन्त्योषधीवनं। सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनं। राकेशं तारकेशं च रोहिणीप्रियसुन्दरं। ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः। श्वेताम्बरः श्वेतवपुः किरीटी श्वेतद्युतिर्दण्डधरो द्विबाहुः। चन्द्रोऽमृतात्मा वरदः शशाङ्कः श्रेयांसि मह्यं प्रददातु देवः। दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवम्। नमामि शशिनं सोमं शम्भोर्मुकुटभूषणम्। क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः। हरस्य मुकुटावासः बालचन्द्र नमोऽस्तु ते। सुधायया यत्किरणाः पोषयन्त्योषधीवनम्। सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनम्। राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः। श्वेताम्बरः श्वेतवपुः किरीटी श्वेतद्युतिर्दण्डधरो द्विबाहुः। चन्द्रोऽमृतात्मा वरदः शशाङ्कः श्रेयांसि मह्यं प्रददातु देवः। दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणम्। क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः। हरस्य मुकुटावासः बालचन्द्र नमोऽस्तु ते। सुधायया यत्किरणाः पोषयन्त्योषधीवनम्। सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनम्। राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः। श्वेताम्बरः श्वेतवपुः किरीटी श्वेतद्युतिर्दण्डधरो द्विबाहुः। चन्द्रोऽमृतात्मा वरदः शशाङ्कः श्रेयांसि मह्यं प्रददातु देवः। दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणम्। क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः। हरस्य मुकुटावासः बालचन्द्र नमोऽस्तु ते। सुधायया यत्किरणाः पोषयन्त्योषधीवनम्। सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनम्। राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः। इति श्रीमन्त्रमहार्णवे चन्द्रमास्तोत्रं सम्पूर्णम्।